पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः
पुनस्त्वादित्या रुद्रावसवस्समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेनत्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः।